त्रिधलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्विदं त्रिशाकैर्बिल्वपत्रै च अच्छिद्रै कोमलै शुभै तव पूजां करिष्यामि एकबिल्वं शिवार्विदं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्विदं सालग्रामेषु विप्रेषु तटभुवनगुपयो यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्विदम् दन्तिकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्या प्रधानेन एकबिल्वं शिवार्विदम् एकं च बिल्वपत्रै च कोटियज्ञं फलं लभेत् महादेवस्य पूजार्थम् एकबिल्वं शिवार्विदं काशीक्षेत्रनिवासं च कालभैरवदर्शनं घायप्रयागमे दृश्यम् एकबिल्वं शिवार्विदम् उमाया सह देवेशं वाहनं नन्दिशङ्करं मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्विदम् ॐ बिल्व अष्टकमिदं पुण्यं यहं पठे शिवः सन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते हर ॐ नमः शिवाय।